अथ 35 सर्गाः। श्रीरामलक्ष्मणयोः अङ्गनिरूपणम्। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वम् इदं मधुरया गिरा। क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं। वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य चिह्नानि लक्ष्मणस्य च वानर तानि भूयः समाचक्ष्व न मां शोकः समाविशेत्। कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं। कथमूरु कथं बाहु लक्ष्मणस्य च शंसमे। एवमुक्तस्तु वैदेह्या हनुमान् पवनात्मजः ततो रामं यथा तत्त्वम् आख्यातुम् उपचक्रमे। जानन्ती बत दिष्ट्या मां वैदेही परिपृच्छसि। भर्तृः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च। यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वदतः शृणुतानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजसादित्यसङ्काशः क्षमया पृथिवी समः। बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता। रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनि लोकेऽस्मिंश्चातुर्वर्ण्यस्य रक्षिता। मर्यादानां च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितो नित्यं ब्रह्मचर्यव्रते स्थितः। साधूनामुपकारज्ञः प्रचारज्ञश्च कर्मणां। राजविद्याविनीतश्च ब्राह्मणानामुपासिता। श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः। यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः। विपुलांसु महाबाहुः कम्बुग्रीवः शुभाननः। गूढचतुस्सुताम्राक्षो रामो देवी जनैः श्रुतः। दुन्दुभिस्वननिर्घोषः स्निग्धवर्णः प्रतापवान्। समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषुचोन्नतः। त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः। त्रिवलीमांस्त्र्यवनतश्चतुर्व्यङ्ग्यस्त्रिशीर्षवान्। चतुष्कलश्चतुर्लेखश्चतुष्किष्कुश्चतुस्समः।
चतुर्दश समद्वन्द्वश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्ठहनुनासश्च पञ्चस्निग्धोष्टवंशवान् दशपद्मो दशबृहत्त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः भ्राता च तस्य द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणैश्चैव तथाविधः तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृत्स्नम् अस्माभिरभिसङ्गतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धरां ददर्श तु मृगपतिं पूर्वजेनावरोपितम् ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनम् वयं तु हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचार्यास्महे राज्यात् पूर्वजेनावरोपितम् ततस्तौ चीरवसनौ धनुप्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सातौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अभिप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्थौ मया प्रीतिः समन्वितौ पृष्ठमारोप्य तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसल्लापात् भृशं प्रीतिरजायत तत्रस्थौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तम् उरुतेजसा ततस्त्वन्नाशजं शोकं रामस्य क्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् तच्छ्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासीन्निष्प्रभोत्यर्थं ग्रहग्रस्त इवांशुमान् ततस्त्वद्गात्रशोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय
हरियूथपः सन्दृष्टा दर्शयामासुर्गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्ववनन्त्यवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितम् पश्यतस्तानिरुदतस्तां यतश्च पुनः पुनः प्रातीपयन्दाशरथेस्तानि शोकहुताशनं शयितं च चिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रात् उत्थापितः पुनः तानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवं सन्न्यवेशयत् स तवादर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यगारमिवाग्नयः तवादर्शनशोकेन राघवः प्रविचाल्यते महता भूमिकम्पेन महानिव शिलोच्चयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्नरतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवावुभावकुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं प्रति ततस्ताभ्यां कुमाराभ्यां वीराभ्यां सहरीश्वरः किष्किन्धां समुपागम्य वालीयुधि निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वर्क्षहरिसङ्घानां सुग्रीवमकरोत्पतिं रामसुग्रीवयोरैक्यं देव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतं स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दश महाबलान् आदिष्टावानरेन्द्रेण हरयश्च महौजसा अद्रिराजप्रतीकाशाः सर्वतः प्रस्थिता महीं ततस्ते मार्गमाणा वै सुग्रीव वचनानुगाः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलस्त्रिभागबलसंवृतः तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसत्तमे भृशं शोकपरीतानाम् अहोरात्रगणो गताः
ते वयं कार्यनैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणान् त्यक्तुं व्यवस्थितः विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्यपदं देव्याः प्राणान् त्यक्तुं व्यवस्थिताः दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्नः पर्यदेवयदङ्गदः तव नाशं च वैदेहि वालिनश्च तथावधं प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशान्निराशानां मुमूर्षतां कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपात् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्व च निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महद्वधं रक्षसा भीमरूपेण त्वामुद्दिश्य यथा तथं जटायुषो वधं श्रुत्वा दुःखितः सोरुणात्मजः त्वां शशंसवरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अङ्गदप्रमुखा सर्वे ततः सम्प्रस्थिता वयं विन्ध्यादुत्थाय सम्प्राप्ताः सागरस्यान्तमुत्तरं त्वद्दर्शनकृतोत्साहा हृष्टास्तुष्टाः प्लवङ्गमाः अङ्गदप्रमुखा सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः अथाहं हरिसैन्यस्य सागरं प्रेक्ष्य सीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं च शोकनिपीडिता एतत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवि दूतो दाशरथेरहं तं मां रामकृतोद्योगं त्वन्निमित्तमिहागतं सुग्रीवसचिवं देवि बुध्यस्व पवनात्मजं कुशली तव काकुत्स्थः सर्वशस्त्रभृतांवरः गुरोराराधने युक्तो लक्ष्मणः शुभलक्षणः तस्य वीर्यवतो देवि भर्तृस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयम् असहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविजयैषिणा दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम्
अपनेष्यामि सन्तापं तवाधिगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवी सागरलङ्घनं प्राप्स्याम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वाम् अभिपत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपं माल्यवान्नाम वैदेहि गिरिणामुत्तमो गिरिः ततोऽभ्यगच्छत् गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थेन दीपतेः पुण्ये शम्बसादनमुद्धरत् तस्याहं हरिणक्षेत्रे जातो वा तेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेहि भर्तृरुक्ता मया गुणाः अचिराद्राघवो देवि त्वामितो नैतानघे एवं विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैः दूतं तमवगच्छति अतुलं जगता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां मुमोचानन्दजं जलम् चारुतत्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यथेति सा अथोवाच हनूमांस्ताम् उत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसि हि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयति शम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इति श्रीमद् रामायणे सुन्दरकाण्डे 35 सर्गाः।